षोडशगणपतिस्तवम्। प्रथमो बालविघ्नेशो द्वितीयस्तरणो भवेत्, तृतीयो भक्तविघ्नेशश्चतुर्थो वीरविघ्नपः, पञ्चमः शक्तिविघ्नेशः, षष्ठो ध्वजगणाधिपः, सप्तमः सिद्धिरुद्दिष्टा उच्छिष्टाश्चाष्टमः स्मृतः, नवमो विघ्नराजः स्याद्दशमः क्षिप्रनायकः, हेरम्बश्चैकदाशः स्याद्द्वादशो लक्ष्मीनायकः, त्रयोदशो महाविघ्नो विजयाख्यश्चतुर्दशः, वृत्थाख्या पञ्चदशः स्यात् षोडशश्चोर्ध्वनायकः। एतत् षोडशकं नाम स्तोत्रं सर्वार्थसाधकं, त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी। तस्य विघ्नः पलायन्ते वैनतेयाद्यथोरगाः, गणेश्वरप्रसादेन महाज्ञानी भवेद्ध्रुवम्। इति षोडशगणपतिस्तवम्।